सर्वकार्यविजयमुलकु सर्वमङ्गलमुलकु श्रीविनायक अष्टोत्तरशतनामावली शुक्लाम्बरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं जायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कम् गजाननमहर्निशम् अनेकदं तं भक्तानां एकदन्तमुपस्महे ॐ श्रीविनायक अष्टोत्तरशतनामावली ॐ विनायकाय विनायका नमः ॐ विघ्नराजाय नमः ॐ गौरीपुत्राय नमः ॐ श्वराय नमः ॐ स्कन्दाग्रजाय नमः ॐ अव्ययाय नमः ॐ पूताय नमः ॐ दक्षाय नमः ॐ अध्यक्षाय नमः ॐ द्विजप्रियाय नमः ॐ अग्निगर्भच्छिदे नमः ॐ इन्द्रश्रीप्रदाय नमः ॐ वाणीप्रदाय नमः ॐ अव्ययाय नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ सर्वतनयाय नमः ॐ सर्वरीप्रियाय नमः ॐ सर्वात्मकाय नमः ॐ सृष्टिकर्त्रे देवाय नमः ॐ अनेकाचिताय शिवाय नमः ॐ धाय नमः ॐ बुद्धिप्रियाय नमः ॐ शान्ताय नमः ॐ ब्रह्मचारिणे नमः ॐ गजाननाय नमः ॐ द्वैमात्रेयाय नमः ॐ मुनिस्तुत्याय नमः ॐ भक्तविघ्नविनाशनाय नमः ॐ एकदन्ताय नमः ं चतुर्बाहवे नमः वों शक्तिसंयुताय नमः ओं लम्बोदराय नमः वं शूर्पकर्णाय नमः वों हरये नमः वों ब्रह्मविदुत्तमाय नमः ओं कालाय नमः ओं ग्रहपतये नमः ॐ कामिने नमः ं सोमसूर्याग्निलोचनाय नमः ओं पाशाङ्कुशधराय नमः ओं चण्डाय नमः ओं गुणातीताय नमः ओं निरञ्जनाय नमः वों अकल्मषाय नमः ओं स्वयं सिद्धाय नमः ओं सिद्धाचितपदाम्बुजा बीजपूरफलासक्ताय नमः ं वरदाय नमः वं शाश्वताय नमः वं कृतिने नमः वों द्विजप्रियाय नमः वों वीतभयाय नमः वों गदिने नमः वो चक्रिने नमः वो इक्षुचापद्रुते नमः वों श्रीदाय नमः वं अजाय नमः उत्पलकराय नमः वों श्रीपतये नमः वं स्तुतिहर्षिताय नमः वों कुलाद्रिभेत्रे जटिलाय नमः ओं कलिकल्मषनाशनाय नमः वो चन्द्रचूडामनये नमः ॐ कान्ताय नमः वो पापहारिणे नमः वं समाहिताय नमः ॐ आश्रिताय नमः वों श्रीकराय नमः वों सौम्याय नमः वं भक्तवाञ्छतदायकाय नमः वों शान्ताय नमः वं कैवल्यसुखदाय सच्चिदानन्दविग्रहाय नमः वों ज्ञानिने नमः वों दयायुताय नमः वों दान्ताय ब्रह्मद्वेषविवर्जिताय नमः वं प्रमत्तदैत्यभयदाय नमः वों श्रीकण्ठाय नमः वों विभुदेश्वराय नमः वों रमाचिताय नमः वों निदये नमः वों नागराजयज्ञोपवीतये नमः वं स्थूलकण्ठाय नमः वों स्वयङ्कर्त्रे नमः वों सामघोषप्रियाय नमः ॐ परस्मै स्थूलतुण्डाय नमः ॐ अग्रण्यै धीराय नमः ॐ वागीशाय नमः ॐ सिद्धिदायकाय नमः ॐ दुर्वाभिप्रियाय नमः ॐ अव्यक्तमूर्तये नमः ॐ अद्भुतमूर्तिमते नमः वं शैलेन्द्रतनुजोद्गखेलनोत्सुखमानसाय नमः वं स्वलावण्यसुदासारजित नमः ॐ मन्मदविग्रहाय नमः ॐ समस्तजगदाधाराय नमः ॐ मायिने नमः ॐ मूषिकवाहनाय नमः ॐ हृष्टाय नमः ॐ तुष्टाय नमः ॐ प्रसन्नात्मने नमः ॐ सर्वसिद्धिप्रदायकाय नमः